शारदाम्बां भजे श्रितकल्पवल्लीं कारुण्यवादां निधिं कलिकल्मषघ्नीं श्री शारदाम्बां भजे श्रीशङ्कराचार्य संसेविताङ्घ्रिं श्रीशृङ्गगिर्याख्यपुर्यां वसन्तीं श्रीशङ्कराचार्य संसेविताङ्घ्रिं श्रीशृङ्गगिर्याख्यपुर्यां वसन्तीं श्रीवाग्विभूत्यादि दानप्रवीणां श्रीवाग्विभूत्यादि दानप्रवीणां श्रीवाग्विभूत्यादि दानप्रवीणां श्रीभारती तीर्थहृत्पद्मवासां श्री शारदाम्बां भजे शङ्कर पूजिते शारदे सर्वसहोदरि शारदे शङ्कर पूजिते शारदे सर्वसहोदरि शारदे शङ्कर पूजिते शारदे सर्वसहोदरि शारदे अभीष्टवरदे शारदे अद्भुतचरिते शारदे अभीष्टवरदे शारदे अद्भुतचरिते शारदे शृङ्गगिरिस्थे शारदे श्रुतिप्रतिपाद्ये शारदे शृङ्गगिरिस्थे शारदे श्रुतिप्रतिपाद्ये शारदे शङ्करपूजिते शारदे सर्वसहोदरि शारदे शङ्करपूजिते शारदे मङ्गलदायिनी शारदे सङ्गीतप्रिये शारदे मङ्गलदायिनी शारदे सङ्गीतप्रिये शारदे कामितवरदे शारदे कोमलचरणे शारदे कामितवरदे शारदे कोमलचरणे शारदे कामितवरदे शारदे कोमलचरणे शारदे शङ्करपूजिते शारदे सर्वसहोदरि शारदे शङ्करपूजिते शारदे सर्वसहोदरि शारदे शङ्करपूजिते शारदे शङ्करपूजिते शारदे शङ्करपूजिते शारदे आपोहिष्ठामयो भवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वश्वतमो रसस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा च नः आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे आप्यायस्वमदिन्तमः सोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः सन्तेपयागुंसि समुयन्तु वाजाः संवृष्णियान्यभिमातिशाः आप्यायमानो अमृताय सोमदिविश्रवागस्योत्तमानिधिष्वा
दधिक्रावण्णो अकारसञ्जिष्णोरश्वस्य वादिनः सुरभिनो मुखाकरत्प्रण आयोगुंसितारिषत् आदधिक्राशवसा पञ्चकृष्णे सूर्य इव ज्योतिषापस्ततान सहस्रसा शतसा वाज्यर्वा प्रणक्तुमध्वासमिमावचागुंसि शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्सवितोत्पुनात्वच्छिद्रेण वसो सूर्यस्य रश्मिभिः घृतं मिमिक्षिरे घृतमस्य योनिर्घृते श्रितो घृतमुवस्य धाम अनुष्वधमावहमादयस्व स्वाहा कृतं वृषभवक्ष्य हव्यम् मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्त्वोषधेः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतम् प्रजासो तत्संहरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरितिन्तरेयम् स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाङ् अदाभ्य याः फलिनेर्या अफला अपुष्पायाश्च पुष्पिणेः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः अपैतु मृत्युरमृतन्न आगन्वैव स्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्येयतागुं रयः स च तान्नश्य चेपतिः परं मृत्यो अनुपरेः पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते ब्रवीमिमानः प्रजागुं रेरिषो मोतवीरान् वातं प्राणं मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृत्योस्त्रायतां पात्वगुंहसो ज्योग्जेवाजरामशीमहि अमुत्रभूयादधयद्यमस्य बृहस्पते अभिशस्तेरमुञ्चः प्रत्योहतामश्विना मृत्युमस्माद्देवानामग्ने हरिगुं हरं तमनुयन्ति देवा विश्वस्येशानम् ब्रह्म सरोपमनुमेदमागादयनं वा विवधेर्विक्रमस्व शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुद्ध्वाति मृत्युन्तराम्यहम् माछिदो मृत्यो मावधेर्मा मे बलं विवृहो मा प्रमोषे प्रजां मा मे रेरिष आयुरुग्ररुचक्षसन्त्वा हविषा विधेमा मानो महान्तमुतमानो अर्भकं मान उक्षं तमुतमान उक्षितम् मानो वधेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररेरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो श्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो मसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि यत्कामास्ते जुहुमस्तन्नो अस्तु भजग्गस्यामपतयोरयेण स्वस्तिदा विशस्पतिर्वृत्रः विमृधो वशे वृषेन्द्रः पुर एतु न स्वस्तिदा अभयङ्करः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् अपमृत्युमपक्षुधम् अपेतः शपथं जहि धानो अग्न आवह रायस्पोषगुं सहस्रिणम् एते सहस्रमयुतं पाशाः मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा जातवेदसे सुनवाम सोममराते यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय संयोः
विश्वानिनो दुर्गः जातवेदः सिन्धुन्ननावादुरितातिपरशे अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यवितातनूना पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सुधस्तात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषितमेड्यो अध्वरेषु सनाच्च होतानव्यस्त स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवेल्लोकयम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महवः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषाणः अश्वपूर्वां रथमध्यां कांसोऽस्मितां हिरण्यप्राकारामार्द्रां तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारां दुराधर्षान् नित्यपुष्टाङ्गरेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये मनसः काममाकोतिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य मयि श्रेयश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्ले तव समे गृहे आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णे यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते धेनामवित्र्यवतो आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवन् देवे जुजुषाणा घृता चेशग्मान्नो वाचमुषते शृणोतु जुष्टो वाचो भूया सञ्जुष्टो वाचस्पतये देवि वाक यद्वाचो मधुमत्तस्मिन् माधा स्वाहा ऋचास्तोमगुं समर्थय गायत्रेण रथन्तरं बृहद्गायत्र वर्तने तिस्रो देवेर्बर्हिरेदगुं सदन्त्विडा सरस्वती भारती महे गृणाना चोदयित्रे सोनृतानां चेतन्ते सुमतेनां यज्ञं दधे सरस्वती पावे रवे कन्या चित्रायुः सरस्वती धियं धात ग्नाभिरच्छिद्रगुं शरणगुं सजोषा दुराधर संगृणते आदित्यैर्नो भारते वष्टु यज्ञगुं सरस्वती सह रुद्रैर्न आवीत इडोपहूता वसुभिः सजोषा यज्ञन्नो देवेरमृतेषु दत्ता पावमानेर्यो अध्येते ऋषिभिः संहृतगुं रसम् तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधोदकम् पावकानः सरस्वती वाजेभिर्वाजिनीवते यज्ञं वष्टुधिया वसुः
सरस्वत्यभिनोने शिवस्यः मापस्फरेः पयसा मानाधक जुषस्वनः सख्या वेश्या च मात्वत्क्षेत्राण्यरणानि गन्मः उत नः प्रिया प्रियासो सप्तस्वसा सुजुष्टा सरस्वते स्तोम्या भूत इमा जिह्वाना युष्मदा नमोभिः प्रतिस्तोमगुं सरस्वति यशस्व तव शर्मन् प्रियतमे उपस्थेयाम शरणन्न वृक्षं देवीं वाचमजनयं तदेवाः तां विश्वरूपाः पशवो वदन्ते सा नो मन्द्रे शमोर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो ॐ देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पोष्णो हस्ताभ्याम् अश्विनोर्भैषज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पोष्णो हस्ताभ्याम् सरस्वत्यै भैषज्येन वीर्यायान्नाद्यायाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् पोष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण श्रियं यशसे बलायाभिषिञ्चामि अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुगुं सरस्वतीगुं सवितारं च वाजिनं सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुगुं सौर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वा सवितुः प्रसवेऽश्विनो बाहुभ्याम् पोष्णो हस्ताभ्यागुं सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्नेस्त्वा साम्राज्येनाभिषिञ्चामीन्द्रस्य बृहस्पतेस्त्वा साम्राज्येनाभिषिञ्चामि तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् सन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शारदे कामितवरदे शारदे कोमलचरणे शारदे कामितवरदे शारदे कोमलचरणे
सर्वसहोदरि शारदे शङ्करपूजिते शारदे सर्वसहोदरि शारदे शङ्करपूजिते शारदे शङ्करपूजिते शारदे शङ्करपूजिते शारदे कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारि किं मनसि भाग्यवताञ्जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वनामकलुषाः कतिवा न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदन्तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकयत्रि हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतान्तवाक्यां किन्नाम दुर्लभमिह त्रिपुराधिवासे
माला रूपाजय नमः कल्याण्यै नमः कल्याणगुणशालिन्यै नमः कल्याणशैलेन्द्रयाजै नमः कमनीयाजै नमः कलावत्यै नमः कमलाक्ष्यै नमः कल्मषक्त्यै नमः करुणामृतसागराजै नमः कदम्बकाननावासाजै नमः कदम्बकुसुमप्रियाजै नमः कन्दर्पविद्याजै नमः कन्दर्पजनकापाङ्गवीक्षणाजै नमः कर्पूरवीडी सौरभ्यकल्लोलितकुब्जटाजै नमः कलिदोषाराजै नमः गजलोचनाजै नमः कर्मादिसाक्षिण्यै नमः कारयत्र्यै नमः कर्मफलप्रदाजै नमः एकाररूपाजै नमः एकाक्षर्यै नमः एकानेकाक्षराकृत्यै नमः एतत्यदित्यनिर्देश्याजै नमः साकृत्यै नमः एवमित्यागमा बोध्याजै नमः एकभक्तिमदर्शिताजै नमः एकाग्रचित्तनिर्ध्याताजै नमः येलासुगन्धजुकराजै नमः यनःकूटविनाशिन्यै नमः एकभोगाजै नमः एकरसाजै नमः एकैश्वर्यप्रदायिन्यै नमः साम्राज्यप्रदाजै नमः एकान्तपूजिताजै नमः यजमानप्रभाजै नमः यजनेकजगदीश्वर्यै नमः एकप्राभवशालिन्यै नमः ईकाररूपाजै नमः ईशित्रे नमः ईप्सितार्थप्रदायिन्यै नमः ईदृगत्यविनिर्देश्याजै नमः ईश्वरत्वविधायिन्यै नमः ईशानादिब्रह्ममज्यै नमः ईक्षित्रे नमः ईक्षणसृष्टाण्डकोट्यै नमः ईश्वरवल्लभाजै नमः इडिताजै नमः ईश्वरार्धाङ्गशरीर ईशाधिदेवताजै नमः ईश्वरप्रेरणकर्जै नमः ईशताण्डवसाक्षिण्यै नमः ईतिबाधा विनाशिन्यै नमः येहाविरहिताजै नमः ईशशक्त्यै नमः ईशत्स्मितारणाजै नमः लकाररूपाजै नमः लक्ष्मीवाणी निषेविताजै नमः लाकन्यै नमः ललनारूपाजै नमः लसद्धाडिवपाटलाजै नमः तत्पालाजै नमः ललाटनयनार्चिताजै नमः लक्षणोज्ज्वलदिव्याङ्गै नमः लक्षकोट्यण्डनायिकाजै नमः लक्षणागम्याजै नमः लब्धकामाजै नमः लतातनवे नमः ललामराजद्रिकाजै नमः लविमुक्तालताञ्चिताय नमः लभ्याजै नमः लज्जाढ्याजै नमः लयवर्जिताजै नमः ह्रीङ्काररूपाजै नमः ह्रीङ्कारनिलयाजै नमः ह्रींपदप्रियाजै नमः ह्रीङ्कारबीजाजै नमः ह्रीङ्कारलक्षणाजै नमः ह्रीङ्कारजपसुप्रेताजै नमः ह्रीमत्यै नमः ह्रींविभूषणाजै नमः ह्रीं शीलाजै नमः ह्रींपदाराध्याजै नमः ह्रींगर्भाजै नमः ह्रींपदा ह्रीङ्कारवाच्याजै नमः ह्रीङ्कारपूज्याजै नमः ह्रीङ्कारपेटिकाजै नमः ह्रीङ्कारचिन्त्याजै नमः ह्रीं नमः ह्रीं शरीरण्यै नमः हकाररूपाजै नमः हरिणेक्षणाजै नमः हरप्रियाजै नमः हराराध्याजै नमः हरिब्रह्मेन्द्रवन्दिताजै नमः हयमेधसमर्चिताजै नमः हर्यक्षवाहनाजै नमः हंसवाहनाजै नमः हत्यादिपापशमन्यै नमः हरिदश्वादिसेविताजै नमः हस्तिकुम्भोत्तुङ्गगजाजै नमः हरिद्राकुङ्कुमादिग्धाजै नमः हर्यश्वाद्यमरार्चिताजै नमः हरिगेसख्यै नमः आदिविद्याजै नमः सकाररूपाजै नमः सर्वज्ञाजै नमः सर्वेश्यै नमः सर्वमङ्गलाजै नमः सर्वकर्तृजै नमः सर्वहन्त्रिजै नमः सनातनाजै नमः सर्वान्वध्याजै नमः सर्वाङ्गसुन्दर्यै नमः सर्वात्मिकाजै नमः सर्वसौख्यदात्रे नमः सर्वविमोहिन्यै नमः सर्वाधाराजै नमः सर्वगताजै नमः सर्वारुणाजै नमः सर्वमात्रे नमः सर्वभूषणभूषिताय नमः ककारार्थाजै नमः कालहन्त्र्यै नमः कामितार्थदाजै नमः कामसञ्जीविन्यै नमः कल्याजै नमः कटिरस्तरमण्डलाजै नमः करभौरवे नमः कचजिताम्बुदाजै नमः कटाक्षसिन्धिकरुणाजै नमः कपालिप्राणनायकाजै नमः कारुण्यविग्रहाजै नमः कामताजै नमः कृपावल्यै नमः कलालापाजै नमः कम्बुकण्ठ्यै नमः करनिर्जितपल्लवाजै नमः कल्पवल्ले समभुजाजै नमः हकारार्थाय नमः हंसगत्यै नमः हटकाभरणोज्ज्वलाजै नमः हारहारिकजाभोगाजै नमः हल्यवर्जिताजै नमः हृत्पदिसमाराध्याजै नमः हठात्कारहतासुराजै नमः हविर्भोक्त्र्यै नमः हार्दसन्दपसापहाजै नमः लीसरासन्दुष्टाजै नमः हानोपादाननिर्मुक्ताजै नमः हर्षण्यै नमः हरिसोदर्यै नमः स्तुत्याय हानिवर्ध्यविवर्जिताजै नमः हयङ्गवेन हृदयाजै नमः लकाराख्याय नमः लतापूज्याजै नमः लयस्थित्युद्भवेश्वरी लास्यदर्शनदुष्टाजै नमः लाभालाभविवर्जिताजै नमः लङ्घ्येतराज्ञाजै नमः जालिन्यै नमः लघुसिद्धिदाजै नमः लाक्षारससवर्णाभाजै नमः लभ्येतराजै नमः लब्धभक्तिसुलभाजै नमः लाङ्गलायुधाजै नमः लग्नजामरहस्तश्रीशारदा प्रवेदिताय लज्जापदसमाराध्याजै नमः लम्बटाजै नमः लकुलेश्वर्यै नमः लब्धमानाजै नमः लब्धरसाजै नमः समुन्नत्यै नमः ह्रीङ्कारण्यै नमः ह्रीङ्काराध्याजै नमः ह्रीमध्याजै नमः ह्रीं शिखाम्नयै नमः ह्रीङ्कारकुण्डाग्ने ह्रीङ्कारशशचन्द्रिकाजै नमः ह्रीङ्कारभास्कररुच्यै नमः ह्रीङ्काराम्भोधचञ्चलाजै नमः ह्रीङ्कारकन्दाङ्कुरिका ह्रीङ्कारेकपरायणाजै नमः ह्रीङ्कारदीर्घिका हंस्यै नमः ह्रीङ्कारोद्यानकेकिन्यै नमः ह्रीङ्कारारण्य ह्रीङ्कारावालवल्लर्जै नमः ह्रीङ्कारपञ्जरशुक्त्यै नमः ह्रीङ्काराङ्गणदीपिकाजै नमः ह्रीङ्कारकन्दरासिंह्यै नमः भृङ्गिकाजै नमः ह्रीङ्कारसुमनोमाध्यै नमः ह्रीङ्कारतरुमञ्जर्यै नमः सकाराख्याजै नमः समरसाजै नमः
సంస్కృతాజై నమః సర్వవేదాంత తాత్పర్య భూమ్యై నమః సదాశ్రయాజై నమః సచ్చిదానందాజై నమః సాధ్యాజై నమః సనకాదిమునిధ్యేయాజై నమః సదాశివకుటుంబిన్యై నమః సకలాధిష్టానరూపాజై నమః సత్యం సర్వప్రపంచ నిర్మాత్రిజై నమః సమానాధికవర్జితాజై నమః సర్వోత్తుంగాజై నమః సద్గుణాజై నమః సకలేష్టదాజై నమః గకారుణ్యై నమః కావ్యలోలాజై నమః కామేశ్వర ప్రాణనాడ్యై నమః కామేశోత్సంగవాసిన్యై నమః కామేశ్వర ఆలింగితాంగ కామేశ్వర సుఖప్రదాజై నమః కామేశ్వర ప్రణయిన్యై నమః కామేశ్వర విలాసిన్యై నమః తపస్సిద్ధ్యై నమః కామేశ్వర మనఃప్రియాజై నమః కామేశ్వర ప్రాణనాథాజై నమః విమోహిన్యై నమః కామేశ్వర బ్రహ్మ విద్యాజై నమః కామేశ్వర గృహేశ్వర్యై నమః ఆహ్లాదకర్జై నమః కామేశ్వర మహేశ్వర్యై నమః కామేశ్వర్యై నమః కామకోటి నిలయాజై కాంక్షిదార్థదాజై నమః లకారుణ్యై నమః లబ్ధరూపాజై నమః లబ్ధతే నమః లబ్ధపాప